भविष्यपुराणम् उत्तरपर्व एकोननवत्यधिकशततमोऽध्यायः। हेमहस्तिरथदानविधिवर्णनम्। श्रीकृष्ण उवाच कथयिष्ये महाराज हेमहस्तिरथं तव यस्य प्रदानाद्भवनं वैष्णवं याति मानवः पर्वकालं समासाद्य संक्रान्तो ग्रहणेऽपि वा कुर्यादेव रथाकारं रथं मणिविभूषितं वलभिर्विचित्रभिश्चतुश्चक्रसमन्वितं चतुर्भिर्हेममातङ्गैर्युक्तं हेमविभूषितं ध्वजे च गरुडं कुर्यात् गोबराग्रे विनायकं लोकपालाष्टकोपेतं ब्रह्मार्कशिवसंयुतं मध्ये नारायणोपेतं लक्ष्मीपुष्टे समन्वितं कृष्णाजिनतिलद्रोणं कृत्वा तं स्थापयेद्रथं नानाफलसमायुक्तम् उपरिष्टाद्वितानकं कौशेयवस्त्रसंवीतम् अम्लानकुसुमार्चितं कुर्यात् पञ्चफलादूर्ध्वम् आशताच्च नरोत्तम ततः स्नात्वा समभ्यर्च्य पितॄन् देवान् यथाविधि त्रिप्रदक्षिणमावृत्य गृहीत कुसुमाञ्जलिः इममुच्चारयेन्मन्त्रं सर्वसौख्यप्रदायकम् नमो नमः शङ्कर पद्मजार्क लोकेश विद्याधर वासुदेवैः त्वं सेव्यसे वेद पुराणयज्ञैस्तेजोहि न स्यन्दन पाहि तस्मात् यत्तत्पदं परमगुह्यतमं पुराणं यत्तत्पदं परमगुह्यतमं पुराणम् आनन्दहेतुगणरूप विमुक्तबन्धाः योगैकमानसदृशो मुनयः समाधो पश्यन्ति तत्त्वमसि नाथ रथेति रूढः यस्मात् त्वमेव भवसागरसम्प्लुतानाम् आनन्दभाण्डचितमध्यगपानपात्रम् तस्मादघौघशमनेन कुरु प्रसादं चामीकरे भरतमाधव सम्प्रदानात् इत्थं प्रणम्य कनके भरतप्रदानं यः कारयेत् सकलपापविमुक्तदेहः विद्याधरामरमुनीन्द्रगणाभिजुष्टम् प्राप्नोत्यसौ पदमितीन्द्रियमिन्दुमौलेः प्राप्नोत्यसौ पदमतीन्द्रियमिन्दुमौलेः कृतदुरितवितानात्तुष्टिसत्त्वह्निपाल व्यतिकरकृतदेहोद्वेगभानोऽपि बन्धून् नयति च पितृपौत्रान् रौरवादप्यशेषात् कृतगजरथदान शाश्वतं सद्मविष्णोः कृतगजरथदान शाश्वतं सद्मविष्णोः इति श्रीभविष्ये महापुराण उत्तरपर्वणि श्रीकृष्णयुधिष्ठिरसंवादे हेमहस्तिरथदानविधिवर्णनं नामैकोननवत्युत्तरशततमोऽध्यायः।